ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि।
ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधम्। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरिरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधम्। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरिरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधम्। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरिरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधम्। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरिरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधम्। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरिरस्तु भुङ्क्ते भोजयते हरि।
ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि।
ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि।
ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरिरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरिरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरिरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरिरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरिरस्तु भुङ्क्ते भोजयते हरि।
ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरीरस्तु भुङ्क्ते भोजयते हरि।
ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरिरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरिरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरिरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरिरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरिरस्तु भुङ्क्ते भोजयते हरि।
ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि।
ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि।
ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरिरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरिरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरिरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरिरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरिरस्तु भुङ्क्ते भोजयते हरि।
ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधम् हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरिरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधम् हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरिरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधम् हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरिरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधम् हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरिरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधम् हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरिरस्तु भुङ्क्ते भोजयते हरि।
ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि।
ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि।
ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि।
ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरिरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरिरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरिरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरिरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरिरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्राशरिरस्तु भुङ्क्ते भोजयते हरि।
ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि।
ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि।
ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि।
ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि।
ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधम्। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधम्। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधम्। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधम्। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधम्। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधम्। हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि।
ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि।
ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि। ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नौ ब्राह्मणहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। अहं वैश्वानरो भूत्वा प्रणिनाम एहमाश्रितः प्राणापानसमयुक्तः पचम्यन्नं चतुर्विधं हरिर्दाता हरिर्भोक्ता हरिरन्नं प्रजापतः हरिर्विप्रा शरीरस्तु भुङ्क्ते भोजयते हरि।